निवेशयन्नमृतं मर्त्यं च हिरण्ययेन सविता रथेना देवो याति भुवना विपश्यन् अग्निं दूतं वृणीमहे होतारं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् येषामीशे पशुपतिः पशूनां चतुष्पदामुत च द्विपदाम् निष्क्रीतोऽयं यज्ञियं भागमेतुरायस्पोषाय यजमानस्य सन्तु ॐ अधिदेवता प्रत्यधिदेवता सहिताय भगवते आदित्याय नमः। सत्येन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्ययेन सविता रथेना देवो याति भुवना विपश्यन् अग्निं दूतं वृणीमहे होतारं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् येषामीशे पशुपतिः पशूनां चतुष्पदामुत च द्विपदाम् निष्क्रीतोऽयं यज्ञियं भागमेतुरायस्पोषाय यजमानस्य सन्तु ॐ अधिदेवता प्रत्यधिदेवता सहिताय भगवते आदित्याय नमः। सत्येन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्ययेन सविता रथेना देवो याति भुवना विपश्यन् अग्निं दूतं वृणीमहे होतारं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् येषामीशे पशुपतिः पशूनां चतुष्पदामुत च द्विपदाम् निष्क्रीतोऽयं यज्ञियं भागमेतुरायस्पोषाय यजमानस्य सन्तु ॐ अधिदेवता प्रत्यधिदेवता सहिताय भगवते आदित्याय नमः। सत्येन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्ययेन सविता रथेना देवो याति भुवना विपश्यन् अग्निं दूतं वृणीमहे होतारं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् येषामीशे पशुपतिः पशूनां चतुष्पदामुत च द्विपदाम् निष्क्रीतोऽयं यज्ञियं भागमेतुरायस्पोषाय यजमानस्य सन्तु ॐ अधिदेवता प्रत्यधिदेवता सहिताय भगवते आदित्याय नमः। सत्येन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्ययेन सविता रथेना देवो याति भुवना विपश्यन् अग्निं दूतं वृणीमहे होतारं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् येषामीशे पशुपतिः पशूनां चतुष्पदामुत च द्विपदाम् निष्क्रीतोऽयं यज्ञियं भागमेतुरायस्पोषाय यजमानस्य सन्तु ॐ